सर्वेभ्यः श्रोतृभ्यः नमः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतपाठे अस्माभिः यद्यत् पठितं तदेकवारं पश्यामः, स्मरामः। द्वन्द्वसमासप्रकरणे वयं स्मः। तत्र त्रयोदशः पाठः गतपाठः प्रवृत्तः। विप्रतिषिद्धं चानधिकरणवाची इति सूत्रे अस्माभिः विचारः कृतः। शीतोष्णं शीतोष्णे इत्यादीनि उदाहरणानि दृष्टानि। ततः नदधिपय आदीनि इति सूत्रं पठितम्। तत्र द्विवचनान्तानि एव पदानि अस्मिन् गणे अस्माभिः दृष्टानि। सूत्रस्य च प्रयोजनं, तद्गतानि उदाहरणानि, विशिष्य ऋक्सामे वाङ्मनसे इत्यादिषु प्रयोगेषु समासान्त अच् प्रत्ययः, पठिष्यमाण अच् प्रत्ययः अपि अत्र स्मृतः। अद्य वयम् अस्मिन् चतुर्दशे पाठे अग्रिमं सूत्रं पठामः। तत्र अग्रिमं सूत्रं भवति अधिकरणैतावत्त्वे च इति। अस्मिन् सूत्रे पदच्छेदः द्रष्टव्यः। अधिकरणैतावत्त्वे इति सप्तमी विभक्तेः एकवचनं भवति। च इति अव्ययं भवति। अधिकरणैतावत्त्वे इत्यत्र विग्रहः ज्ञातव्यः। तत्र अधिकरणं नाम द्रव्यं। तदस्माभिः गतसूत्रे अपि पठितम्। विप्रतिषिद्धं चानधिकरणवाची इत्यत्र प्रकृते अपि अधिकरणशब्दस्य स एव अर्थः ग्राह्यः, न तु पारिभाषिकः अधिकरणशब्दः भवति सः अर्थः अत्र ग्राह्यः। नाम आधारार्थः न ग्राह्यः, द्रव्यार्थः एव ग्राह्यः। अतः व्याख्याता कथयन्नस्ति अधिकरणं द्रव्यं तस्य एतावत्त्वं इयत्ता विशेषः। एतावत्त्वं नाम इयत्ता, इयत्ता विशेषः एतावत्त्वम् इत्युच्यते। कथं विग्रहः कृतः एव, तथा इतोपि अन्तः प्रविश्य कथं विग्रहः इति चेत् एतावत्त्वम् इत्यस्य कथं तत्र का शक्तिः इति चेत् एतावतः भावः एतावत्त्वं तस्य भावस्त्वतलौ इत्यनेन त्व इति प्रत्ययः कृतः। त्वप्रत्ययान्ताः नपुंसकलिङ्गे भवन्ति इति लिङ्गानुशासननियमः अस्माभिः पठितः वर्तते। एतावतः भावः एतावत्त्वं समीचीनम्। अधिकरणस्य एतावत्त्वम् अधिकरणैतावत्त्वम् इति। तस्मिन् अधिकरणैतावत्त्वे एवं रीत्या षष्ठी तत्पुरुषसमासः अत्र भवति। समीचीनम्। इदानीं सूत्रार्थः प्रवेष्टव्यः वर्तते। तत्र एतावत्त्वं नाम इयत्ता इति उक्तमेव। इयत्ता अर्थात् परिमाणम् इति। कीदृशं परिमाणं? द्रव्यगतं परिमाणम् इति। अतः सूत्रार्थः उच्यते। तदाह द्रव्यसङ्ख्यावगमे इति। द्रव्यसङ्ख्यावगमे एकवत् एव इति नियमः न स्यात्। नदधिपय आदीनि इत्यस्मात् सूत्रात् न इत्यनुवर्तते। द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यतः द्वन्द्वः इत्यनुवर्तते। द्विगुरेकवचनम् इत्यतः एकवचनम् इत्यपि अनुवर्तते।
समीचीनम्। अतः प्रकृते तत्र एवं रीत्या अर्थः क्रियते, नाम द्रव्यसङ्ख्यावगमे इति। एकवद् एव भवतु इति नियमः न भवति इति। नाम एकवद् भावः न भवति यदि द्रव्यसङ्ख्यावगमः जायमानः भवति तदा, अथवा द्रव्य तत्र अधिकरणस्य नाम द्रव्यस्य एतावत्त्वं गम्यमानं भवति। अधिकरणस्य एतावत्त्वे नाम इयत्तायां गम्यमानायाम् अथवा परिमाणे गम्यमाने, एतावत्त्वं नाम इयत्ता अथवा परिमाणम्, एतादृशाः अर्थाः तत्र ग्राह्याः स्पष्टतायै। द्वन्द्वः एकवद् न भवति इति। समासावयवभूतपदानाम् अर्थः अधिकरणमित्युच्यते। समासस्य अवयवभूतानि यानि पदानि भवन्ति तेषां यः अर्थः सः अधिकरणमित्युच्यते। तस्य एतावत्त्वं नाम तस्य परिमाणं, तत्र परिमाणत्वेन संख्या तत्र विवक्षिता वर्तते। नाम संख्यागतं परिमाणम्, अनुवृत्त्या संख्या न लभ्यते, परन्तु व्याख्यानात् संख्यागतं परिमाणमेव अत्र विवक्षितं भवति इति सूत्रार्थः। अग्रे किं कथयन्नस्ति व्याख्याता चेत् तत् पश्यामः। समस्यमानपदार्थस्य इयत्ता विशेषे तदेव नाम समस्य नियम द्वन्द्वघटकपदानि यानि सन्ति येषां पदानां मेलनेन द्वन्द्वसमासः सिद्धः भवति, तत् समस्यमानपदार्थस्य इयत्ता विशेषे खलु, नाम परिमाणविशेषे पदान्तरसमभिव्याहारगम्ये इत्यर्थः। नाम सः इयत्ता विशेषः पदान्तरसमभिव्याहारद्वारा गम्यते, नाम अवगम्यते। पदान्तरसमभिव्याहारगम्यः सः इयत्ता विशेषः भवति। कस्य इयत्ता विशेषः भवति? पदार्थस्य इयत्ता विशेषः भवति। कस्य पदार्थस्य, कीदृशस्य पदार्थस्य इयत्ता विशेषः भवति चेत् समस्यमानपदार्थस्य इयत्ता विशेषः सः भवति इति। पदान्तर समभिव्याहार, तत् पदान्तर नाम कस्यचित् अन्यस्य संख्यावाचकस्य पदस्य समभिव्याहारे नाम प्रयोगे सति तत् कथं तद् उदाहरणे स्पष्टी भविष्यति। समीचीनम्। नियमो नेति इति कथयति। उदाहरणम् अपि द्रक्ष्यामः, परन्तु नियमो नेति इति नियमः न, नाम एकवद् एव इति नियमः न। एतादृश सूत्रार्थः कुतः उक्तः? द्वन्द्वे एकवद्भावः न भवति इति एव साक्षात् कुतः न उच्यते? तत्र स्वारस्यं वर्तते, अत्र किञ्चित् अग्रे वदिष्यति। अहम् अग्रिमं विचारं कथयामि इत्यतः पूर्वम्, अथवा व्याख्यातुः अग्रिमं विचारं कथयेम, सूत्रार्थसम्बद्धं विचारं विचारयेम, ततः पूर्वम् उदाहरणानि एव द्रक्ष्यामः। उदाहरणं दत्तं दशदन्तोष्ठाः। यद्यपि व्याख्यातरा अग्रेपि चर्चयिष्यते, परन्तु सूत्रस्य प्रवृत्तिं सरलतया आदौ अवगत्य ततः अत्र अन्यं विचारं वयं श्रोष्यामः। दशदन्तोष्ठाः इति तत्र दन्ताश्च ओष्ठाश्च खलु। ओष्ठशब्दः पुल्लिङ्गे एव किल। एकक्षणम्। ओष्ठः पुल्लिङ्गे अस्ति। समीचीनम्। तर्हि दन्ताश्च ओष्ठाश्च इति तत्र एकवद्भावः न भवति। दन्ताः प्राण्यङ्गत्वं भजन्ते, ओष्ठाः अपि प्राण्यङ्गत्वं भजन्ते। अतः द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यनेन अत्र एकवद्भावः प्राप्तः भवति, परन्तु सः एकवद्भावः अत्र न भवति, परन्तु अत्र इतरेतरयोगः एव भवति। एकवद्भावात् समाहारत्वमपि न भवति, समाहारत्वात् नपुंसकत्वमपि न भवति। दन्तोष्ठाः इति प्रयोगः, दन्तोष्ठम् इति
प्रयोगः न भवति। परन्तु कीदृश अवस्थायां न भवति इति चेत् तदवगन्तव्यम्। द्रव्यसङ्ख्यावगमे अथवा अधिकरणैतावत्वे तत्र बुद्धिविशेषेण कर्तव्या। नाम समासघटकद्रव्यानि यानि वर्तन्ते अथवा तत्र समासावयवभूतानि यानि पदानि वर्तन्ते तेषां संख्यातः परिमाणे स्वीकर्तव्ये अथवा परिमाणे गम्यमाने, संख्याद्वारा परिमाणे गम्यमाने एकवद्भावः न भवति। यथा तत्र ओष्ठाः दन्ताश्च आहत्य कति सन्ति, अतः उच्यते दशदन्तोष्ठाः इति। तर्हि तत्र 8 दन्ताः भवन्ति, 2 ओष्ठौ भवतः मेलनेन दशदन्तोष्ठाः इति कथयामः। यदा तु एतादृश अधिकरणैतावत्वं न विवक्षितं भवति अथवा अधिकरणैतावत्वम् अस्माभिः न कर्तव्यं भवति, एषा इयत्ता अथवा इदं परिमाणम् अस्माभिः संख्यागतं परिमाणम् अस्माभिः तत्र न परिगणनीयं भवति, तदा तु तत्र एकवद्भावः भवितुम् अर्हति प्राण्यङ्गत्वात्। दन्ताश्च ओष्ठाश्च दन्तोष्ठम् इति एवं खलु। अतः एव तत्र शिक्षायाम् उच्यते वकारस्य दन्तोष्ठम् इति। तदा सः अपि प्रयोगः सिद्ध्यति। एवमेव हस्तौ च पादौ च इति अस्माभिः तत्र प्राण्यङ्गत्वस्य उदाहरणं दृष्टं, हस्तपादम् अथवा पाणिपादम् इति। तत्रापि यदि एतादृश अधिकरणैतावत्वं गम्यमानं भवति, नाम संख्यया परिमाणविवक्षा यदि भवति पदान्तरसमव्यवहारद्वारा, पदान्तरसमव्यवहारः तत्र कस्य नाम संख्यावाचकस्य एव पदस्य भवति। दशदन्तोष्ठ इत्यत्र दश इति पदान्तरं प्रयुक्तम्, अतः तेन ज्ञातम् ओहो अत्र अधिकरणैतावत्वं गम्यमानं वर्तते। एवमेव 2 पाणी 2 पादौ इत्येतत् सामान्येन समाहारविवक्षायाम् अधिकरणैतावत्वं यत्र न विवक्षितं भवति तत्र वयं पाणिपादम् इति कथयामः। पाणिपादं प्रक्षाल्य गच्छामि अथवा किमपि तथा प्रयोगं कुर्मः। यदा तु तत्र पदान्तरसमव्यवहारं कृत्वा संख्यावाचकम् अपि वाक्ये निवेश्य समासघटक पाणिपादौ अनयोः तत्र परिमाणविशेषः संख्यया अस्माभिः ग्राह्यः भवति, तदा तत्र समाहारः न भवति, इतरेतरयोगः भवति। यथा 4 पाणिपादाः इति वक्तुं शक्नुमः। यथा दशदन्तोष्ठाः एवं 4 पाणिपादाः इत्यपि प्रयोगः भवितुम् अर्हति। परन्तु उभयत्रापि तत्र अर्थविशेषविवक्षा वर्तते। अत्र अधिकरणैतावत्वे गम्यमाने एव इतरेतरयोगद्वन्द्वः, समाहारे तु सर्वदा नपुंसकत्वम् एव इति अपि अस्माभिः बुद्धौ स्थापनीयम्। अतः दशदन्तोष्ठाः इति उदाहरणम् अत्र दत्तम्। व्याख्यात्रापि चर्चयिष्यते। कुतः विषयः भ्रमाय न स्यात्, व्याख्यागतं विचारं श्रुत्वा विषयः भ्रमाय यथा न स्यात् तथा मया आदौ एव उदाहरणानि अत्र स्पष्टीकृतानि। समीचीनम्। इदानीं वयं व्याख्याता किं कथयन् अस्ति तद्विषये पश्यामः। नियमो नेति सूत्रार्थः कथं कृतः? सूत्रार्थः कृतः द्रव्यसङ्ख्यावगमे एकवद् एव इति नियमः न स्यात्। एवं रीत्या सूत्रार्थः कृतः। तत्र कथयति ब्रह्मप्रजापति इत्यादौ समाहारः एव द्वन्द्वः इति नियमस्य प्रकृतस्य अप्रवृत्तेः एकत्वनिषेधः पूर्वसूत्रे आश्रितः। समीचीनम्। अस्माभिः पूर्वसूत्रे सः विचारः अवगन्तव्यः इति मया गतपाठे उक्तमासीत्। किमुक्तं तत्र पुनः दृष्टिं कुर्वन्तु। अत्र गणे प्रजापति व्याख्यायाम् अत्र गणे प्रजापति इत्यादि पठितम्।
समाहारद्वन्द्वः एव इति नियम प्रक्रमेऽपि नानेन नियमस्य एव निषेधः ब्रह्म प्रजापति इत्यादौ नियमस्य अप्राप्तेः नाम तस्य नियमस्य प्राप्तिः न भवति किन्तु एकत्वस्य एव नाम चार्थे द्वन्द्वः इति समाहार इत्यनेन प्राप्तः यः समाहारद्वन्द्वः समाहारगतम् एकत्वं यत् प्राप्तं तस्य निषेधः फलति इति उक्तं सः विषयः अस्माकं बुद्धौ स्यात् इति अहं विश्वसिमि अतः अग्रे किं कथयति नाम एतादृश सूत्रार्थकरणं कुतः इति इत्यत्र अग्रे विचारः प्रवर्त्स्यति अग्रे कथयन्नस्ति एषः किञ्चित् शेखरगतं विचारमपि कथयन्नस्ति यावत् शक्यम् अस्माभिः अवगमनाय प्रयासः कर्तव्यः ब्रह्मप्रजापति इत्यादौ समाहारः एव द्वन्द्वः इति नियमस्य प्रकृतस्य अप्रवृत्तेः नाम सः नियमः तत्र न प्रवर्तते इति कृत्वा एकत्वनिषेधः पूर्वसूत्रे आश्रितः नाम केन एकत्वनिषेधः केन प्राप्यमाणम् एकत्वम् इत्युक्ते चार्थे द्वन्द्वः इत्यनेन समाहारः यः प्राप्यमाणः तत् समाहारनिष्ठं यद् एकत्वं तत्र प्राप्यमाणम् अस्ति तस्य निषेधः पूर्वसूत्रे अस्माभिः आश्रितः इति कथयति अत्र कथयति इह तु बाधकाभावात् खलु प्रकृतस्य नियमस्य एव निषेधः आश्रितः इति भावः समीचीनम् अत्र तु बाधकाभावात् नाम अयं नियमः बाधकः न भवति कस्य न भवति इत्येतत् समाहारगतः यः द्वन्द्वः तद् समाहारद्वन्द्वः चार्थे द्वन्द्वः इति सूत्रगतः यः समाहारः तस्य समाहारस्य प्रकृते प्रवृत्तिः न भवति कुतः यतः अत्र अधिकरणैतावत्वं गम्यमानं वर्तते इति कृत्वा प्रकृतस्य नियमस्य एव प्रकृतः नियमः कः तदेव जातिरप्राणिनाम् इति प्रकृतस्य नियम इति सूत्रबलात् प्रकृतः यः नियमः नाम समाहारद्वन्द्वः एव स्यात् यथा तस्य नियमस्य एव निषेधः आश्रितः वर्तते इति भावः इति वक्तुम् इष्यते सूत्रकारेण नियमो न स्यात् इति पंक्त्या द्रव्यसंख्यावगमे एकवद् एव इति नियमः न स्यात् नाम एकवद् भावः केन द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यनेन प्राप्यमाणः यः एकवद्भावनियमः सः प्रकृते न भवति इति एतद् वक्तुं तत्र सः एकवद्भावः एव स्यात् इति नियमः एकवद्भावः एव भवति इति नियमः न स्यात् इति कृत्वा एतादृशः सूत्रार्थः तत्र कृतः समीचीनम् अग्रे उदाहरति किं दशदन्तोष्ठाः इति तदस्माभिः उदाहरणं विचारितमेव तत्र किं कथयति दन्ताश्च ओष्ठाश्च इति विग्रहः कथयति इतरेतरयोगद्वन्द्वोऽयं न तु समाहारद्वन्द्वः समासार्थसमाहारविशेषणीभूत समस्यमानपदार्थानां पदान्तरलभ्यदशत्वसापेक्षत्वेन असामर्थ्यात् नाम समाहारः कुतः न इतरेतरयोगः एव कुतः इति चेत् तत्र कथयति समासार्थसमाहार विशेषणीभूत नाम समासार्थं नाम समासस्य कृते समाहार विशेषणीभूत समस्यमानपदार्थानां नाम तत्र समाहारस्य विशेषणीभूतानि यानि समस्यमानानि पदानि भवन्ति तेषाम् अर्थानां पदान्तरलभ्य दशत्वसापेक्षत्वेन प्रकृते दशदन्ताः इति दश दन्तोष्ठाः दन्तोष्ठाः इति पदम् अतिरिच्य अन्यत् पदं कस्य अन्यस्य पदस्य समव्याहारः प्रकृते वर्तते इति चेत् समव्याहारः नाम निवेशः प्रयोगः सः शब्दः वर्तते दश इति अतः तत्पदान्तरलभ्य दशत्वसापेक्षत्वेन अतः तेन सापेक्षत्वं वर्तते असामर्थ्यात् समीचीनम् अतः प्रकृते संख्या निश्चिता काचित् संख्या परिगण्यमाना वर्तते अतः संख्यया अत्र एतावत्त्वं क्रियमाणं वर्तते अतः तत्सामर्थ्यात् प्रकृते समूहः वक्तुं न शक्यते एवं खलु यदि पदान्तरसमव्याहारः एव न स्यात् दश इति संख्यावाचकेन शब्देन तत्र परिगणनविशेष एव न क्रियमाणः स्यात् तर्हि तु तत्र
अपेक्षा तर्हि तु समाहारः भवितुमर्हति स्म, परन्तु दश एव परिगणनीयाः वर्तन्ते। दश आदाय एव तत्र दश इति संख्या परिमाणविशेषमादाय एव तत्र अस्माभिः एतावत्त्वं कर्तव्यं वर्तते, इयत्ता कर्तव्या वर्तते इति कृत्वा एव प्रकृते समाहारः न भवति, समाहाराय प्रकृतयोग्यता नास्ति इत्यर्थः। समीचीनम्। इतरेतरयोगद्वन्द्वस्तु भवत्येव, सः तु भवत्येव। कुतः? तत्र समस्यमानपदार्थानामेव प्रधानत्वात्। उपमिदं व्याघ्रादिभिः इति सूत्रभाष्ये प्रधानस्य सापेक्षत्वेऽपि समासाभ्युपगमात्। तत्र प्रधानस्य सापेक्षत्वे सत्यपि, नाम मिथः सापेक्षत्वे सति, नाम तत्र पदान्तरगत अर्थस्य सापेक्षत्वे सति। पूर्वं समाहारे तु किं जातं? पदान्तरस्य सापेक्षत्वात् तत्र समाहारः भवितुं नार्हति स्म। कुतः? असामर्थ्यं तत्र उत्पद्यते स्म। इतरेतरयोगद्वन्द्वे तु दश इत्यादि पदान्तरस्य सापेक्षत्वेऽपि तत्र समासः भवितुम् अर्हति, तत्र भाष्यस्य सम्मतिः वर्तते। उपमिदं व्याघ्रादिभिः इति सूत्रभाष्ये प्रधानस्य सापेक्षत्वेऽपि समासाभ्युपगमात् इति। ततश्च अत्र एकवद् एव इति नियमाभावे सति, इति नियमस्य अभावे सति असामर्थ्यात् समाहारत्वे निवृत्ते, नाम असामर्थ्य समाहाराय यत्र सामर्थ्यं न भवति तस्य निवृत्तौ सत्यां परिशेषात्, तर्हि अवशिष्टः कः? इतरेतरयोगः एव खलु। समाहारः यदि असामर्थ्यवशात् निवृत्तश्चेत् तर्हि इतरेतरयोगः एव अवशिष्टः। अतः इतरेतरयोगत्वम् एव अवतिष्ठते, नाम तस्य एव अत्र प्रवृत्तिः भवति इत्यर्थः। समीचीनम्। अग्रे कथयति, यदि तु एकत्वं न स्यात् इत्येव व्याख्यायेत, नाम एकत्व एव इति नियमः न स्यात् इति सूत्रार्थम् अकृत्वा सूत्रार्थः एवं यदि क्रियेत, यदि तु एकत्वं न स्यात् इत्येव व्याख्यायेत तर्हि का पत्तिः? तर्हि कथयति, तर्हि समाहारद्वन्द्वो न इत्यर्थः पर्यवस्येत्। एवं खलु? तर्हि एतादृशः एव अर्थः खलु आगमिष्यति। समाहारद्वन्द्वः न भवति इत्येव तत्र अर्थः स्यात्। तथा सति दशदन्तोष्ठाः इति इतरेतरयोगद्वन्द्वः न स्यात् खलु। कुतः? द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इति तन्निषेधात्। द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यनेन तस्य निषेधः प्रवर्तेत इति कथयन्नस्ति। कस्य? इतरेतरयोगद्वन्द्वस्य निषेधात् इत्यर्थः। परन्तु अयम् अर्थः कुतः लब्धः? कुतः प्रसूयेत इति चेत् समाहारद्वन्द्वः न इति यदि अर्थः अस्माकं पुरतः लब्धः तर्हि पक्षे इतरेतरयोगद्वन्द्वः अपि न स्यात्, तस्यापि द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यनेन निषेधः स्यात् इति। तर्हि यत्किमपि न स्यात्, समाहारोऽपि न स्यात्, इतरेतरयोगोऽपि न स्यात् इति अस्य अभिप्रायः। तथा च वाक्यमेव स्यात्, तर्हि वाक्यत्वेनैव सर्वदा व्यवहारः स्यात्। दशदन्ताः ओष्ठाः च इत्येव स्यात्। दन्ताश्च ओष्ठाश्च इत्येव स्यात्। कथयति, किञ्च समाहारद्वन्द्वनिषेधोऽयं व्यर्थः एव। समाहारद्वन्द्वस्य अयं निषेधः व्यर्थः एव इत्यपि स्यात्। उक्तरीत्या सापेक्षत्वेन असामर्थ्याद् एव अप्राप्तेः। यदि तथा रीत्या साक्षात् एव व्याख्यानं कुर्मः तदा एताः सर्वाः अपि आपत्तयः जायेरन् इति कथयन्नस्ति। अतः एकवत् इति नियमो न स्यात् इति एव व्याख्येयम्, नाम एवं रीत्या एव तत्र व्याख्यानं कर्तव्यम्। एवञ्च प्राण्यङ्गनिबन्धनस्य एकवदेव स्यादिति नियमस्य खलु। प्राण्यङ्गनिबन्धनस्य एकवदेव स्यात् इति नियमस्य इतरेतरयोगद्वन्द्वनिवृत्तिफलस्य अनेन निषेधे सति इतरेतरयोगद्वन्द्वस्य अवस्थितिः फलति इति पदमञ्जर्यां हरदत्तेन तत्र प्रतिपादितं वर्तते। अतः विशेषाय
तत्रापि वयं द्रष्टुं शक्नुमः। अस्तु, सन्ति अत्र महान्तः एतादृशाः विचाराः विद्वद्भिः कृताः वर्तन्ते। नाम सूत्रार्थे तत्र वैशिष्ट्यम् अस्ति। सूत्रार्थः अत्र विचिन्त्य अस्माभिः कर्तव्यः भवति। साक्षात् तत्र एकवद्भावः न भवति इति कृत्वा तत्र काः काः आपत्तयः भवितुम् अर्हन्ति इति तत्र अस्ति विचारः कृतः। शेखरकारेण अपि अत्र विशेषेण सुदीर्घः विचारः कृतः वर्तते। प्रकृते तु एषः पदमञ्जरी ग्रन्थम् आदाय काशिका ग्रन्थस्य महद्व्याख्यानं भवति। पदमञ्जरी इति हरदत्त विरचितं, न्यास इति व्याख्यानमपि भवति, जिनेन्द्रबुद्धि महोदयेन रचितं। प्राचीन वैयाकरणशूराः इमे भवन्ति। यद्यपि एते सर्वेपि नव्याः तान् पठित्वा एव उत्पन्नाः वर्तन्ते, अतः तेषामपि विचाराः नितान्तम् आदरणीयाः वर्तन्ते। अतः तत्रत्यं विचारं कञ्चन अत्र उपस्थापितवान्। भवतु, एतेषु विचारेषु यदि भवन्तः इतोपि मया सम्यक्तया मूलतः अपि एतेषां विचाराणाम् अस्य कृतस्य विचारस्य तत्र स्पष्टता कर्तव्या चेत् पुनः पुनः पठनीयः एषः विचारः। पौर्वापर्यं सम्बन्धं च सम्यक् बुद्धौ संस्थाप्य पुनः पुनः पठ्यते, निश्चयेन तत्र अवगमनं भवति। परन्तु सद्यः अयं विचारः नापि यदि बुद्धिगतः अभूत् तर्हि सूत्रं सूत्रार्थः तस्य उदाहरणं सूत्रस्य प्रयोजनं च एतावत्तु सामान्येन तु अस्माभिः निश्चयेन अवगन्तव्यम् एव। भवतु इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। एवं तर्हि दन्तोष्ठाः पाणिपादाः एते अपि प्रयोगाः भवन्ति, परन्तु पदान्तरसमव्यवहारे 10 दन्तोष्ठाः 4 हस्तपादाः एवं रीत्या अधिकरणैतावत्वे गम्यमाने एव सामान्येन समाहारत्वविवक्षायां तु दन्तोष्ठं पाणिपादं हस्तपादम् इत्येव समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं वर्तते द्वन्द्वे तत्र एकशेषविधायकम् अन्तिमं सूत्रं वयं पठन्तः स्मः। इतः परं तत्र अन्या काचित् व्यवस्था उपपक्ष्यते। सूत्रं वर्तते विभाषा समीपे। विभाषा इति प्रथमान्तं वर्तते, समीपे इति सप्तम्यन्तं वर्तते। अधिकरणैतावत्वे च इत्यतः अधिकरणैतावत्वे इत्यनुवर्तते। द्वन्द्वश्च प्राणिदूरिसेनाङ्गानाम् इत्यतः द्वन्द्वः इत्यनुवर्तते। द्विगुरेकवचनम् इत्यतः एकवचनम् इति अनुवर्तते। एकवचनम् इत्यस्य अनुवर्तनम् अपि एतावत्पर्यन्तम् एव भवति। एतत् अन्तिमं सूत्रम् एकवद्भावप्रकरणस्य। तर्हि प्रविशामः सूत्रार्थम्। किं कथिति व्याख्याता पश्यामः। अधिकरणैतावत्वे इत्यनुवर्तते उक्तमेव। समीपे इत्यस्य सामीप्येन परिच्छिन्ने सति इत्यर्थः। एवं खलु। इदानीं तत्र एतावत्वं यद् अस्माभिः परिगणनीयं वर्तते, कर्तव्यं वर्तते, तत्र सामीप्यगतम् एतावत्वम् अस्माभिः परिगणनीयं वर्तते। तद् उदाहरणेषु इतोपि स्फुटं भविष्यति। समीपे इत्यस्य सामीप्येन परिच्छिन्ने इत्यर्थः, परिच्छिन्ने सति इत्यर्थः गम्यते इत्यर्थः। भवतु, उदाहरणेषु इतोपि स्पष्टी भविष्यति। फलितमाह नाम सूत्रार्थं पश्यन्तु। अधिकरणं किं भवति इति वयं सर्वं जानीमः, गतसूत्रे स्पष्टीकृतवन्तः स्मः। अधिकरणेति सूत्रार्थः। अधिकरणैतावत्वस्य लेखनदोषः कश्चन वर्तते, टङ्कणदोषः। अधिकरणतावत्वस्य इति जातमस्ति, अधिकरणै इति कुर्वन्तु। ऐकारं वृद्धिजन्यम् ऐकारं योजयन्तु। यदि भवतां पुस्तकेषु लेखनदोषः अस्ति तर्हि किं कथयति। अधिकरणैतावत्वस्य सामीप्येन परिच्छेदे समाहारः एव इत्येवं रूपः नियमः वा स्यात् इति। किमपि नास्ति। अधिकरणैतावत्वे च इति गतसूत्रम् अस्माभिः पठितं, तत्र विकल्पः क्रियमाणः अस्ति। विकल्पः अस्ति, परन्तु
कश्चन अर्थविशेषः अपि तत्र अतिरिक्तः योज्यमानः वर्तते। नाम अधिकरणैतावत्वस्य सामीप्यम् अपेक्षितं तत्र। अतः सामीप्येन परिच्छेदे, नाम सामीप्येन परिच्छेदं नाम तदेव तस्य परिमाणे ग्राह्ये समाहारः एव इत्येवं रूपः यः नियमः, सः नियमः विकल्पेन स्यात्। नाम एकस्मिन् पक्षे स्यात्, अपरस्मिन् पक्षे न स्यात् इति। एवं खलु? वृत्तिकारः एवं लिखति सूत्रार्थम्, अधिकरणैतावत्वस्य समीपे अर्थे गम्यमाने द्वन्द्वः विभाषा एकवद् भवति इति। अस्तु, अर्थः तु समानः एव अस्ति। अग्रे तत्र अस्माभिः इदानीम् उदाहरणं द्रष्टव्यं वर्तते। तत्र उदाहरणं कथयति, अग्रे किं कथयति पश्यन्तु। उपदशन् दन्तोष्ठम्, उपदशाः दन्तोष्ठाः इति कथयति। तर्हि पश्यन्तु, अत्र सामीप्यं नाम अधिकरणैतावत्वे सामीप्यमपि कथं गम्यमानं वर्तते, सा स्पष्टता प्रकृते पदान्तर समभिव्याहारेण ज्ञास्यते। कस्य अन्यस्य पदस्य अत्र समभिव्याहारः क्रियमाणः वर्तते चेत् उपदशम्, यथा गतसूत्रे दश इत्येव आसीत्, अत्र उपदशम् इति अस्ति। तेन अत्र एतावत्वस्य सामीप्यार्थः स्फुटः भविष्यति। समीचीनम्। किं कथयति? दशानां समीपे इत्यर्थे अव्ययीभावः क्व उपदशम् इत्यत्र। समीचीनम्। यथा उपकृष्णम्, उपघटम् इत्यादयः प्रयोगाः अस्माभिः साधिताः, तद्वदेव अत्रापि। तत्र उपदशम् इत्यत्र दशानां समीपे इति भवति। उपदशन् इति शब्दात् समासान्तः प्रत्ययः विधातव्यः। अव्ययीभावः अस्ति। तत्र अन् इति सूत्रम् अस्माभिः पठितमासीत्। तेन समासान्तः प्रत्ययः भवति वा? अञ्झयः इति समासान्तः केचन टच विधायकाः शब्दाः पठिताः क्व अव्ययीभावप्रकरणे। एकवारं दृष्टिं कुर्मः। उपदशम् इत्यस्य रूपसिद्धिमपि कुर्मः। झयः नपुंसकादन्यतरस्याम् अन्नन्तम् यत्क्लीबम् तदन्तात् अव्ययीभावात् टच् वा स्यात्। उपचर्मम्, उपचर्म, उपदशन् इत्यपि अन्नन्तत्वमेव भजते खलु। सत्यम्। अनश्च नपुंसकादन्यतरस्याम्। समीचीनम्, लब्धम्। टच् इति भविष्यति। ततः अन् इत्यस्य नस्तद्धिते इत्यनेन लोपः भविष्यति। उपदश उपदशसु अम् उपदशम् इति। समीचीनम् भवतु। तस्य रूपसिद्धिः न प्रधानः विषयः। अत्रत्यः तु विषयः अधिकरणैतावत्वे सामीप्ये गम्यमाने समाहारः एव भवति इति नियमस्य विकल्पः। समीचीनम्। कथयति? उक्तरीत्या असामर्थ्येऽपि वचनसामर्थ्यात् समाहारद्वन्द्वः। समीचीनम्। असामर्थ्यं कथं भवति इति अस्माभिः गतसूत्रे व्याख्याने प्रतिपादितम्। अतः एव तत्र उक्तं समाहारः न भवति, परन्तु इतरेतर योग एव भवति। अतः नाम पदान्तर समव्यवहारवशादेव तत्र पदघटक द्वन्द्वघटकपदानां सापेक्षत्वेन अन्यस्य पदस्य पदान्तरस्य सापेक्ष संख्यावाचकस्य पदस्य सापेक्षत्वेन तत्र असामर्थ्यं जायते। अतः समाहारो न भवति इति पूर्वम् उक्तम्। परन्तु प्रकृते वचनसामर्थ्यात् तत्र असामर्थ्ये सत्यपि समासः भविष्यति। वचनं नाम किं? वचनं नाम इदमेव। किम्? आरभ्यमाणम् इदं वचनं वर्तते। किम्? विभाषासामीप्ये इति। समीचीनम्। आम्। तर्हि अग्रे कथयति? समानलिङ्ग वचनत्वात् अव्ययीभावस्य एव अनुप्रयोगः इति भाष्यम्। प्रकृते नाम अस्मिन् उदाहरणे
उपदशं दन्तोष्ठम् इति। उपदशाः दन्तोष्ठम् इति कुतः न उच्यते इति चेत् न तथा न, अत्र समानलिङ्गवचनत्वात् अव्ययीभावस्य, अत्रापि किञ्चित् लेखनदोषः अस्ति, अव्ययभावस्य इति जातमस्ति, तत्र अव्ययीभावस्य इति कुर्वन्तु व्याख्यायाम्। समानलिङ्गवचनत्वात् अव्ययीभावस्य एव अनुप्रयोगः इति भाष्यम्, इति भाष्ये उच्यते। अतः अत्र दन्तोष्ठम् इत्यस्य समानलिङ्गम् एव अव्ययीभावस्थं पदम् उपदशम् इति प्रयुक्तम् इत्यर्थः। अतः एव अग्रे कथयति, अतः एव उपदशं दन्तोष्ठेन इत्यादि सिद्धम्। उपदशम् इति अव्ययत्वं भवति, तस्य तृतीया विभक्तेः एकवचने उपदशम् इत्येव भवति। अतः उपदशं दन्तोष्ठेन इति प्रयोगः सिद्धः भवति, तेऽपि सोऽपि प्रयोगः सिद्धः भवति इत्यर्थः। अतः भाष्ये प्रामाण्येन अत्र दन्तोष्ठम् इत्यत्र पदान्तरं यद्वयं स्वीकुर्मः येन एतावत्त्वं गम्यते, सामीप्यञ्च गम्यते, तद् अव्ययीभावस्य एव पदम् अत्र स्वीक्रियते भाष्ये प्रामाण्यात्। भवतु। कथयति समीपसमीपिनोः अभेदविवक्षायां सामानाधिकरण्यम्। समीचीनम्। समीपसमीपिनोः, समीपिनः के वर्तन्ते इति चेत् दन्ताः ओष्ठाश्च एते एव तत्र एते समीपिनः वर्तन्ते। सामीप्यं नाम समीपं, समीपाः के वर्तन्ते, समीपता का अत्र वर्तते, तो सामीप्यं किं वर्तते नाम तयोः सामीप्यम् इत्यर्थः। कथयति न अग्रिमया पंक्त्या एषा पंक्तिः स्पष्टै भविष्यति। अग्रे कथयति नवत्व संख्यदन्तोष्ठसमूहः खलु, एकादशत्व संख्यदन्तोष्ठसमूहः वा इति बोधः। नव संख्या या वर्तते सा संख्या 10 इति संख्यायाः समीपस्था वर्तते। एवं एकादशी या संख्या वर्तते सा संख्या अपि तत्र 10 इति संख्यायाः समीपस्था संख्या वर्तते। अतः उपदशं दन्तोष्ठम् इति कः बोधः जायते इति चेत् नवत्व संख्यदन्तोष्ठसमूहः, दन्तानाम् ओष्ठानां च यः समूहः वर्तते सः नवसंख्याकः वर्तते इति, अथवा नवसंख्यः वर्तते इति खलु। अथवा एकादशत्व संख्यदन्तोष्ठसमूहः, अत्र दन्तानाम् ओष्ठानां च यः समूहः वर्तते सः एकादशत्व संख्याकः वर्तते इति। अतः प्रकृते समीपसमीपिनोः अभेदविवक्षायां प्रकृते सामानाधिकरण्यम् उच्यते। क्व उपदशं दन्तोष्ठम् इत्यादिषु प्रयोगेषु उपदशं दन्तोष्ठम् इत्यनयोः सामानाधिकरण्यं वर्तते इत्यर्थः। उपदशं दन्तोष्ठेन इत्यत्रापि सामानाधिकरण्यमेव। कुतः? यतः उपदशम् इति तत्र अव्ययीभावत्वात्, अव्ययीभावस्य अव्ययत्वात् तृतीया विभक्तेः एकवचने उपदशम् इत्येव भवति इत्यर्थः। समीचीनम् इति कश्चन विचारः अत्र प्रतिपादितः। ततः कथयति विकल्पेन खलु एकवद्भावः इति एवं रूपः नियमः यः अस्ति सः विकल्पेन भवति इत्युक्तं खलु। अतः कथयति पक्षे उपदशाः दन्तोष्ठाः इतरेतरयोगद्वन्द्वे अपि उदाहरति। तत्र कथयति इतरेतरयोगद्वन्द्वोऽयं दशानां समीपे ये सन्ति ते उपदशाः इति बहुव्रीहिः। एवं खलु संख्यया व्यया सन्नादूराधिकसंख्याः संख्येये इति सूत्रपठनसमये अस्माभिः एतादृशाः प्रयोगाः पठिताः सन्ति, पठिताः आसन्, डजन्ताः इति भवन्तः स्मरेयुः। तत्रापि सामीप्यार्थः भवति। एवं खलु दशानां समीपे सन्ति ये उपदशाः इति बहुव्रीहिः। कः अर्थः प्रतिप्रसूतः भवति? नव एकादश वा इत्यर्थः। कथयति बहुव्रीहेः एव अत्र अनुप्रयोगः समानलिङ्गवचनत्वादिति भाष्यम्। अत्र बहुव्रीहेः एव अनुप्रयोगः कर्तव्यः।
कुतः एतदन्तोष्ठाः इति इतरेतर योग द्वन्द्वस्थेन पदेन सह समानलिङ्गता अपेक्षिता पदान्तर समिविहारे सत्यपि अथवा अत्र अन्यत् पदं यत् तस्य विशेषणत्वेन श्रूयमाणं वर्तते अथवा तत्र अधिकरणैतावत्वं येन पदेन गम्यमानं वर्तते तत् संख्यावाचकं पदम् अतः अत्र बहुव्रीहि एव आश्रीयते यत्र तु समाहारः आश्रीयते तत्र तु अव्ययीभावः एव आश्रीयते अतः उपदशं दन्तोष्ठम् इति तत्र कथ्यते अत्र तु इतरेतर योगद्वन्द्वे तु बहुव्रीहिः एव तत्र स्वीकर्तव्यः क्व यत् अन्यत् पदम् अत्र अधिकरणैतावत्वपरकं स्वीकृतं वर्तते उपदशाः इति समीचीनम् इति एतावान् विषयः एतत् सूत्रगतः वर्तते इदानीं वयम् अग्रिमं विधानं प्रविशामः इति एतावत् पर्यन्तम् अस्माभिः द्वन्द्वश्च प्राणिदूरिसेनाङ्गानाम् इत्यतः आरभ्य विभाषा समीपे इति सूत्रं यावत् समग्रम् अपि एकवद्भावप्रकरणं पठितम् अष्टाध्यायी ग्रन्थस्थम् अस्मिन् एकवद्भावप्रकरणे एकं सूत्रं तत्पुरुषसम्बद्धं द्विगुरेकवचनम् इति तत्त्वस्माभिः तत्पुरुषसमासप्रकरणे पठितम् अन्यानि सर्वाणि अपि इमानि सूत्राणि 15 सूत्राणि द्वन्द्वविषयाणि भवन्ति द्वन्द्वश्च प्राणितूरिसेनाङ्गानाम् इत्यतः द्वन्द्वः इति अधिकारवशात् इति अनुवर्तनवशात् अतः एतेषाम् अस्याः एकवद्भावव्यवस्थायाः यदि अस्माकं बुद्धौ उपस्थितिः वर्तते तदा वयं कदापि तत्र प्रयोगवेलायां प्रयोगलेखनवेलायां तत्र भ्रमं न प्राप्नुमः शुद्धं सुसंस्कृतम् एव वयं लिखामः भवतु नाम वदामश्च अस्तु इदानीम् अस्माभिः द्वन्द्वविषये षष्ठाध्यायः अस्ति प्रवेष्टव्यः षष्ठाध्यायः तत्रापि तृतीयः पादः तृतीये पादे च तृतीयः पादः उत्तरपदाधिकारसम्बद्धः भवति कुतः यतः तत्र आदौ एव आद्यमेव सूत्रं तस्य भवति अलुगुत्तरपदे इति तस्यापि चर्चा अत्र करिष्यते इदानीम् अग्रे द्वन्द्वविषयिणी काचिद् विशिष्टा व्यवस्था उच्यमाना वर्तते तत्र तृतीये पादे अपि 25 सूत्रं भवति आनङ्कृतो द्वन्द्वे अत्र आनङ् इति प्रथमान्तं भवति ऋतः इति षष्ठी विभक्तेः एकवचनं भवति द्वन्द्वे इति सप्तमी विभक्तेः एकवचनं भवति तत्र अनुवर्तनम् अस्माभिः द्रष्टव्यं वर्तते सूत्राणां परन्तु अत्र अवधानं कुर्वन्तु इतः परम् अस्माभिः आनङ् विधायकां सूत्रद्वयं पठनीयं वर्तते खलु अग्रिमं देवताद्वन्द्वे च इति इदञ्च एतत् सूत्रम् अस्तु तत्र एतत् सूत्रं प्रति विद्यायोनिसम्बन्धेभ्यः इति पदमनुवर्तते ऋतो विद्यायोनिसम्बन्धेभ्यः इत्यस्मात् सूत्रात् अलुगुत्तरपदे इति उत्तरपदे इत्यस्य अधिकारः अस्ति एव भवतु व्याख्याता अपि एतत् सर्वं कथयिष्यति अतः वयं साक्षात् सूत्रार्थप्रपञ्चं प्रविशामः व्याख्याता कथम् आरभते
आनङ्कृतो द्वन्द्वे विद्यायोनिसम्बन्धवाचिनामिति सूत्रार्थः क्रियमाणः वर्तते विद्यायोनिसम्बन्धवाचिनाम्। विद्या शब्दः अस्माभिः ज्ञायते एव, तस्य अर्थः कः भवति इति वयं जानीमः। योनि इति शब्दस्य अपि अर्थं वयं जानीमः, यथा अस्माकं सर्वेषां मानवयोनिः वर्तते। तत् गतः कश्चन सम्बन्धः वर्तते, यथा मातुः सकाशात् उत्पन्नः, पितुः सकाशात् उत्पन्नः, अतः मानवयोनौ अहम् अस्मि। अतः योनिगतसम्बन्धः तत्र विवक्ष्यते। अतः विद्यागतसम्बन्धः योनिगतसम्बन्धश्च अत्र विवक्षितः वर्तते। अस्तु, तस्य उदाहरणम् इतोपि तस्य स्पष्टता इतोपि उदाहरणेषु भविष्यति। भवतु, किं कथयति? विद्यासम्बन्धवाचिनां योनिसम्बन्धवाचिनां च इत्यर्थः। अग्रे कथयति ऋतो विद्यायोनिसम्बन्धेभ्यः इत्यतस्तदनुवृत्तेरिति भावः। अयं विषयः अस्माभिः विचारितः, अग्रे आगच्छन्तु। ऋदन्तानाम् इति सूत्रार्थे मूले मूले पश्यन्तु। विद्यायोनिसम्बन्धवाचिनां, ततः परं किम् उक्तवान्? ऋदन्तानाम् इति। ऋतु इति तत्र तपरकरणं, नाम ह्रस्व ऋकारान्ताः एव गृहीष्यन्ते, एवं खलु? कथयति बहुत्वे व्यत्ययेन ऋतः इति एकवचनम्, एवं खलु? सूत्रे तु ऋतः इति एकवचनत्वेन प्रयुक्तम्। सूत्रार्थकरणसमये रुदन्तानाम् इति बहुत्वेन उच्यमानं वर्तते। कथम् इति चेत् व्यत्ययेन तत्र बहुत्वे एकवचनं प्रयुक्तं वर्तते। तादृशः अर्थः व्यत्ययद्वारा लभ्यते। स च व्यत्ययः अस्माभिः पूर्वमपि बहुधा चर्चितः वर्तते। विभक्तिषु अपि सः व्यत्ययः भवति, वचनेषु अपि सः व्यत्ययः भवति। इतोपि तस्य विशालं क्षेत्रं वर्तते। वयं तत्सूत्रपठनसमये तत्स व्यत्ययविषये विस्तरेण ज्ञास्यामः, एवं किल? बहुत्वे व्यत्ययेन ऋतः इति एकवचनम् सूत्रे, अतः तत्र बहुत्वार्थः लभ्यते ऋदन्तानाम् इति व्यत्ययबलात्। कः अर्थः आयाति? ऋदन्त सर्वावयवकानाम् इत्यर्थः। तत्र ये केऽपि ऋकारान्ताः सन्ति शब्दाः तेषाम् इति। ऋदन्ताः सर्वे अवयवाः यस्य सः येषां ते ऋदन्त सर्वावयवकाः, तेषां ऋदन्त सर्वावयवकानाम् इति, खलु? ततः अग्रे कथयति सूत्रार्थे किम्? द्वन्द्वे आनङ् स्यात् इति। नाम विद्या योनिसम्बन्धवाचिनः सन्ति ये शब्दाः, तेऽपि कीदृशाः? ऋदन्ताः, ऋकारान्ताः। तेऽपि क्वा द्वन्द्वे यदि भवन्ति तर्हि तेषाम् आनङ् इति भवति। समीचीनम्। अग्रे व्याख्याता कथयति ऋतः इत्यनुवर्तमाने पुनः ऋतः इत्युक्तिः एतदर्थः इति भावः। किमर्थः? सर्वावयवकानाम् इति अर्थस्य लाभाय। अत्र अवधानं कुर्वन्तु किञ्चित्। अवधानं तु सर्वत्रैव कर्तव्यम्, अत्र विशेषेण अवधानं कुर्वन्तु। ऋतो विद्यायोनिसम्बन्धेभ्यः इत्यतः विद्यायोनिसम्बन्धेभ्यः इति यथा अनुवृत्तिपरतया स्वीकृतं तद्वत् ऋतः इत्यपि स्वीक्रियताम्। कुतः अत्र पुनः ऋतः इति उच्यमानं वर्तते? यथा तत्रापि ऋतः इति पठितमेव वर्तते, तस्य साक्षात् तत्र अनुवर्तनं समग्रमेव सूत्रमत्र स्वीक्रियताम्। कुतः अत्र अतिरिक्ततया ऋतः इति पठितं सूत्रकारेण? आनङ् द्वन्द्वे इत्येव सूच्यताम्, लाघवं भवति खलु? आनङ् ऋतो द्वन्द्वे इति वक्तव्यस्य अपेक्षा का? इत्येतत् तद् कथयन्नस्ति अत्र। बहुत्वे व्यत्ययेन ऋतः इति क्षन्तव्यः। अतः ऋतः इत्यनुवर्तमाने पुनः ऋतः इत्युक्तिः
एतदर्थः इति भावः। नाम एतदर्थः वर्तते। किमर्थः वर्तते? नाम पूर्वं यः अर्थः स्वीकृतः कः? ऋदन्त सर्वावयवकानाम् इति। नाम द्वन्द्वे सर्वे अपि अवयवाः अथवा द्वन्द्वघटकपदानि सर्वाणि अपि ऋकारान्तानि एव अपेक्षितानि। तत्र पूर्वपदं यद् वर्तते तस्य अपि ऋकारान्तत्वमेव अपेक्षितम्, उत्तरपदं यद् वर्तते तस्य अपि ऋकारान्तत्वम् एव अपेक्षितम्। अवधानेन शृण्वन्तु। सूत्रार्थे वक्ष्यते उत्तरपदे परतः। नाम उत्तरपदे परतः एतेषां ऋकारान्तानाम् आनङ् इति आदेशः भवति। तच्च ङित्वात् अन्त्यस्य ऋवर्णस्य स्थाने एव भवति। एतादृशम् उदाहरणं वयं पूर्वं पठितवन्तः स्मः। आरम्भे एव पठितवन्तः, द्वन्द्वस्य आरम्भे एव पठितवन्तः स्मः। तत्र मया उक्तम् आसीत् विशेषेण अग्रे स्पष्टता भविष्यति, अतः अत्र स्पष्टता जायते। तर्हि पुनः वदामि, द्वन्द्वे तत्रैव अयम् आनङ् आदेशः उत्तरपदे परतः भविष्यति यत्र तद्गतद्वन्द्वस्य सर्वाणि अपि पदानि ऋकारान्तानि एव भवन्ति। यस्य आनङादेशः कर्तव्यः वर्तते तस्य एव ऋकारान्तत्वम् अपेक्षितम् इति तु सत्यम्, परन्तु उत्तरपदं यद् वर्तते तस्य अपि ऋकारान्तत्वम् एव अपेक्षितं, तदा एव आनङादेशः इति एतद् ध्वनयितुम् पुनः अत्र ऋतः इति पदग्रहणं कृतम् इति विशेषेण बुद्धौ स्थापयन्तु, अग्रे स्पष्टी भविष्यति। अपेक्षितं चेत् ध्वनिं पृष्ठे कृत्वा पुनः शृण्वन्तु। भवतु। अग्रे उत्तरपदे परतः उत्तरपदे परे इति उक्तं सूत्रार्थे कुतः अयमर्थः लब्धः इत्येतत् कथयति। अलु उत्तरपदे इत्यधिकारादिभावः। अलु उत्तरपदे इति आद्यमेव सूत्रम् अस्य पादस्य पठितं, ततः उत्तरपदे इति आयाति इत्यर्थः। समीचीनम्। तत्र उदाहरणे प्रविशति। किम्? होतापोतारौ इति। होता च पोता च इति विग्रहः, अलौकिकविग्रहः। होतृसु पोतृसु चार्थे द्वन्द्वः समासः प्रातिसंज्ञा सुब्लुक्। होतृपोतृ इति आयाति। समीचीनम्। ततः कथयति अग्रे, विद्याद्वारक एक यज्ञ ऋत्विक्त्व कृतः सम्बन्धः इति। नाम अत्र विद्यागत सम्बन्धः वर्तते। विद्यायोनि सम्बन्धेभ्यः इति अनुवर्तते खलु। अतः प्रकृते विद्याद्वारकः सम्बन्धः वर्तते। तत् किं कथ्यते? विद्याद्वारक एक यज्ञ ऋत्विक्त्व कृतः सम्बन्धः। नाम एकस्मिन् एव यज्ञे ऋत्विक्त्व द्वारा उत्पन्नः एषः सम्बन्धः। नाम कश्चन विद्यागत सम्बन्धः अत्र होतरि पोतरि च वर्तते। समीचीनम्। होता यः यज्ञं करोति, हवनं करोति इति। तत्र पोता अपि ऋत्विक विशेषः एव। नाम ऋग्वेदसम्बद्धं यः यागस्य अनुष्ठानं करोति इति। विष्णोः अपि नामान्तरं तत्र भवति। अतः प्रकृते उभयोः मध्ये विद्यागतः सम्बन्धः वर्तते। विद्या च का प्रकृते तदेव यज्ञगतः विषयः चेत् अथवा ऋत्विक्त्वविषयः चेत् विद्या तु तत्र गम्यमाना भवत्येव खलु। वेदः स्वयमेव विद्या वर्तते। वेदे तत्र ऋत्विक्त्व प्रसंगः यदि अस्ति तर्हि निश्चयेन सः विद्यापरकः एव विषयः वर्तते। अतः प्रकृते होतरि पोतरि च यः सम्बन्धः वर्तते सः सम्बन्धः विद्यागतः सम्बन्धः वर्तते। अतः
तं विद्यागतं सम्बन्धं पुरस्कृत्य एव प्रकृते आणङ् इति आदेशः भवति इत्यर्थः। एवं खलु? होता तत्र होता भवति नाम पोता अर्थात ऋत्विक् इति भवति। होता तत्र यज्ञगतः पुरुषविशेषः भवति। अस्तु, अथवा यः यज्ञं कारयति करोति वा सः। अतः अत्र विद्यागतः सम्बन्धः अस्ति, अतः आणङ् इति आदेशः भवति। कदा? उत्तरपदे परतः। उत्तरपदं किम् अस्ति परतः? पोतृ, तच्च ऋकारान्तम् अस्ति। अपि च यस्य आणङ् आदेशः कर्तव्यः अस्ति सोऽपि ऋकारान्तः एव अस्ति, सः कः? होतृ इति। अतः कथयति आणङि ङकारः इत् किम् अवशिष्यते? आन। अकारः उच्चारणार्थः सोऽपि गच्छति, आहत्य किम् अवशिष्यते? आन् इति अवशिष्यते। ततः कथयति ङिच्च इत्यन्तादेशः। अतः होतृ इत्यत्र रेप् ऋ वर्णस्य स्थाने आन इति का स्थितिः जाता? होत आन, होतान पोत्रि इति स्थितिः जाता। होतान पोत्रि। ततः न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः। किमवशिष्टम्? होता पोत्रि। कथयति नकारस्तु रपरत्व निवृत्त्यर्थम् इति भाष्ये स्पष्टम्। नकारः यदि न पठ्येत, आ इत्येव पठ्येत, तर्हि उर्णन् रपरः इत्यनेन उः स्थाने विद्यमानः यः एषः अण् आरूपः यदि आन् इति न पठ्येत, आ इत्येव पठ्येत, तर्हि सः रपरसन् प्रवर्तेत। न लोपः यदि कृतः तर्हि रपरत्वाय अवसरः एव नास्ति। यतः उः स्थाने अत्र अण् न प्रवर्तते, अपि तु आन् इति प्रवर्तते। आन् इति तु अण् एषा युक्तिः अस्ति। अतः सर्वं ऋषिणा विचार्य एव विहितं वर्तते इत्यर्थः इति भाष्ये अपि स्पष्टम् अस्ति इति कथयति। समीचीनं। तर्हि होता पोतृ औ ऋदुष्णस्पुरोदंसो नेहसाञ्च इत्यनेन गुणः वा? होता पोतृ, तदेव स्वादिकार्यं कृत्वा गुणः एव वक्तव्यः। कः न सर्वनामस्थाने परतः करोति वा? ऋदुषणस्पुरोदंसो नेहसाञ्च अकारान्तानाम् अङ्गानाम् उषनस्पुरुदंस अनेहस इत्येतेषां च असम्बुद्धौ सौ परतः अनङ्गादेशः भवति इति। तेन न स्यात्। तर्हि का व्यवस्था अत्र अस्ति? द्विवचने सा व्यवस्था द्रष्टव्या। तत्तु सौ परतः एव ऋदुषणस्पुरोदंसो नेहसाञ्च। ऋतोङ्गि सर्वनामस्थानयोः। समीचीनं समीचीनं। तेन अत्र गुणः ऋकारस्य स्थाने। अतः होता पोतर सु खलु। ततः उपधः दीर्घः केन? अप्तृ च स्वस्त्रीर्नप्तृनेष्ट्रिपोत्री इत्यादि। किमायतम्? होता पोतार क्षन्तव्य सून औ प्रत्ययः अस्ति। होता पोतार औ मेलनेन होता पोतारौ इति सिद्ध्यति। एवमेव अग्रिमेषु अपि उदाहरणेषु रूपसिद्धिं स्मरन्तो शब्दाधिकारे या रूपसिद्धिः अस्माभिः पठिता सा भवतु नाम। इति एकम् उदाहरणं साधितं। होता पोतारौ इति अग्रे वदति किम्? होतृपोतृ नेष्टोद्गातारः इति समासस्य आरम्भे अपि अस्माभिः इदम् उदाहरणं चर्चितमासीत्, भवन्तः स्मरेयुः। तत्र अनेकमन्यपदार्थे इत्यस्मात् सूत्रात् अनेकम् इति पदानुवृत्तेः अनेकम् अपि पदं द्वन्द्वे समस्यते कथयति। अग्रे कथयति व्याख्यातः कथयति अत्र पोतृशब्दस्य च न आनङ्, अनयोः आनङ् न भवति। कुतः? कुतः चेत् कथयति खलु नेष्टृशब्देन व्यवधानात् उत्तरपदपरकत्वाभावात्। उत्तरपदपरकत्वं खलु अपेक्षितम्।
अतः होतृपोतृ इत्यनयोः शब्दयोः उद्गात्रि इति यत् उत्तरपदत्वं वर्तते, उत्तरपदं यद् वर्तते तत्परे परतः न लभ्यते। कुतः? नेष्ट्र इति शब्देन व्यवधानं कृतं वर्तते। अतः अत्र होतृपोतृ इत्यनयोः शब्दयोः किं न भवति? अनङ् न भवति, आनङ् न भवति, अपि तु होतृशब्दस्य एव आनङ् भवति, एवं खलु? अतः होतृपोतृ नेष्टान् उद्गातृ नकारलोपः, होतृपोतृ नेष्टा उद्गातृ गुणः, होतृपोतृ नेष्टोद्गातृ बहुवचने पूर्वदेव गुणः उपधा दीर्घः जस् प्रत्यय परतः होतृपोतृ नेष्टोद्गातारः इति प्रयोगः सिद्ध्यति। समीचीनम्। इदमपि उदाहरणं विद्यासम्बन्धगतमेव वर्तते, खलु? किं कथयति अग्रे? नेष्टृशब्दस्य व्यवधानात् उत्तरपदपरगत्वाभावात् इति पठितं। ततः अग्रे किं कथयति? तथा च नेष्टृशब्दस्य एव अत्र आनङ् भवति, न तु अन्येषाम्। अग्रे किं कथयति? उत्तरपदेन तु न पूर्वपदमाक्षिप्यते। उत्तरपदेन तु न पूर्वपदम् आक्षिप्यते। समर्थसूत्रे नेष्टृशब्दस्य आनङ् दर्शनात् इति। पूर्वपदस्य आक्षेपः प्रकृते उत्तरपदेन इत्यनेन नास्ति, अन्यथा पूर्वपदं यद् वर्तते उत्तरपदेन तु क्षन्तव्यः, सत्यं, न इत्येव उक्तमस्ति मध्ये। उत्तरपदेन तु पदेन तु न पूर्वपदम् आक्षिप्यते। नाम अस्मिन् सूत्रे यत् पूर्वपदं वर्तते, प्रथमं यद् वर्तते, किम् अस्मिन् उदाहरणे किं होतृ पोतृ नेष्ठोद्गातारः उत्तरपदमस्ति चेत् तर्हि होतृ इति अस्य पूर्वपदत्वेन अत्र आक्षेपः स्यात् इति चेत् तथा न अत्र अर्थः। तथा चेत् अस्मिन् उदाहरणे यत् पूर्वपदं वर्तते तस्य एव आनङ् स्यात्, उपान्तिमस्य नेष्ट्र इत्यस्य आनङ् न स्यात्। अतः तादृशः अर्थः अत्र नाक्षिप्यते। कुतः इति चेत् समर्थसूत्रे नेष्ट्र शब्दस्य आनङ् दर्शनात्। नाम समर्थप्रविधि इति सूत्रे एतादृश उदाहरणेषु नेष्ट्र इति शब्दस्य एव तत्र आनङ् विहितः वर्तते। अतः तत् सामर्थ्यात् वयम् इदम् अवगच्छामः इत्यर्थः। समीचीनम् इति अद्य अस्माभिः आनङ्कृतो द्वन्द्वे इति सूत्रे विद्यासम्बन्धवाचकानामेव द्वन्द्वे व्यवस्था उक्ता। योनिसम्बन्धवाचकानाम् उदाहरणानि अग्रे पठनीयानि वर्तन्ते, अपि च अन्येपि विशिष्टाः विचाराः अत्र अस्माभिः विधातव्याः वर्तन्ते। ते विचाराः सर्वेपि अग्रिमपाठे करिष्यन्ते। अद्य तावत् अस्य पाठस्य अत्रैव उपसंहारः। एवञ्च 14. पाठः एषः समाप्तिं गतः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।